कवचं राघवेन्द्रस्य यतीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकम् ऋषिरस्यापणाचार्यः छन्दोनुश्च प्रकीर्तितम् देवता श्रीराघवेन्द्र गुरुरिष्टार्थसिद्धये अष्टोत्तरशतं जप्यं भक्तियुक्तेन चेतसा मुह्यति प्रद्योतनद्योतधर्मकूर्मासने स्थितम् खद्योतनद्योतं प्रतापं राममानसम् धृतकाषाय वसनं तुलसीहारवक्षसं दोर्दण्डविलसद्दण्डकमण्डलविराजितम् अभयज्ञानमुद्राक्षमालालोलकराम्बुजम् योगीन्द्रवन्द्यपादाब्जं राघवेन्द्रगुरुं भजे शिरो रक्षतु मे नित्यं राघवेन्द्रोऽखिलेश्वरः पापाद्रिपाटने वज्रः केशान् रक्षतु मे सदा क्षमासुरगणाधीशो मुखं रक्षत मे गुरुः हरिसेवालब्धसर्वसम्पत्पालं ममावतु देवस्वभावोऽवतु मे दृशौ तत्त्वप्रदर्शकः इष्टप्रदाने कल्पद्रुश्रोते श्रुत्यर्थबोधकः भव्यस्वरूपो मे नासां जिह्वा मेऽवतु भव्यकृते हास्यं रक्षतु मे दुःखतोलसङ्गाग्निचर्यकः सुखधैर्यादिसुगुणो भ्रुवौ मम सदावतु गोष्ठौ रक्षतु मे सर्वग्रहनिग्रहशक्तिमान् उपप्लवोदधे सेतुर्दन्तान् रक्षतु मे सदा निरस्तदोषो मे पातु कपोलौ सर्वपालकः निरवज्यमहावेशः कण्ठं मेऽवतु सर्वदा कर्णमूले तु प्रत्यर्थिमूकत्वाकरवाङ्मम परिवादिजये पातु हस्तौ सत्तत्त्ववादकृत् करो रक्षतु मे विद्वत्परिज्ञेयविशेषवान् वाग्वैखरी भव्यशेषजैवक्षस्थलं मम सती सन्तानसम्पत्तिभक्तिज्ञानादिवृद्धिकृत् स्तनो रक्षतु मे नित्यं शरीरव्याधिहानिकृत् पुण्यवर्धनपादाब्जाभिषेकजलसञ्चयः नाभीं रक्षतु मे पार्श्वौ द्युनदीतुल्यसद्गुणः पृष्ठं रक्षतु मे नित्यं तापत्रयविनाशकृत् कटिं मे रक्षतु सदा वन्द्या सत्पुत्रदायकः जघनं मेऽवतु सदा व्यङ्गस्वङ्गसमुद्धितः गुह्यं रक्षतु मे पापग्रहारिष्टविनाशकृत् भक्ताघविध्वंसकरनिजमूर्तिप्रदर्शकः मूर्तिमान् पातु मे रोमराघवेन्द्रो जगद्गुरुः सर्वतन्त्रस्वतन्त्रोऽसौ जानुनी मे सदावतु जङ्घे रक्षतु मे नित्यं श्रीमद्वमतवर्धनः विजयीन्द्रकरोज्जोत्थसुधीन्द्रवरपुत्रकः गुल्फौ श्रीराघवेन्द्रो मे यतिराट् सर्वदावतु पादौ रक्षतु मे सर्वभयहारिकृपानिधिः ज्ञानभक्तिसुपुत्रायुर्यशः श्रीपुण्यवर्धनः करपादाङ्गुली सर्वा ममावतु जगद्गुरुः प्रतिवादिजयस्वान्तभेदचिह्नादरो गुरुः सभावतु मे सर्वान् सर्वशास्त्रविशारदः अपरोक्षीकृतिश्रीशः प्राच्युं दिशि सदावतु सदक्षिणे चावतु मां समुपेक्षितभावजः अपेक्षितप्रदाता च प्रतीच्यामवतु प्रभुचः
दया दाक्षिण्य वैराग्य वाक्पाटवमुखान्तिकः दोदीच्यानामवतु मां शापानुग्रहशक्तिमान् निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधशोर्ध्वं चावतु मामष्टाक्षरमनूदितः आत्मातीयागदासिग्नो मां रक्षतु विजुक्षुषा चतुर्णां च पुमध्वानां दाता प्रातः सदावतु सङ्गमेव तु मां नित्यं तत्त्ववित् सर्वसौख्यकृत् मध्याह्ने गम्य महिमां मां रक्षतु महायशाः मृतहोतः प्राणदाता सायज्ञे मां सदावतु वेदिष्टपुरुषो जीवी निसीधे पातु मां गुरुः वह्निस्तमालिकोद्धरता वह्निता पात्सदावतु समत्रटीकां व्याख्याता गुरुर्मे विषयेवतु कान्तारेवतु मां नित्यं भाष्यसङ्ग्रहकृद्गुरुः सुधा परिमलोद्धर्ता सुच्छन्दस्सु सदावतु राजचोरविषव्याधियादो वन्यं मृगादिभिः अपस्मारापहर्तानः शास्त्रवित् सर्वचावतु गतौ सर्वत्र मां पातुपनिषदर्धकद्गुरुः ऋग्व्याख्यानकृदाचार्यश्चित्रक्षतु मां सदा मन्त्रालयनिवासी मां जाग्रत्काले सदावतु न्यायमुक्तावलीकर्ता स्वप्ने रक्षतु मां सदा मां पातु चन्द्रिका व्याख्याकर्ता सुष्ठौ तत्तत्कृत् सुतन्त्रदीपिकाकर्ता मुक्तौ रक्षतु मां गुरुः गीतार्थसङ्ग्रहकर्ता सदा रक्षतु मां गुरुः श्रीमद्वमुतदुग्धाब्धिचन्द्रोऽवतु सदा नघः इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनम् ययिदं पठते नित्यं नियमेन समाहितः अदृष्टिः पूर्णदृष्टिः स्यादेकमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानः समृद्धिमान् पीत्वा वारिशरो येन कवचेनाभिमन्त्रितम् जहाति कुक्षिगानरोगान् गुरुवर्यप्रसादितः प्रदक्षिणनमस्कारान् गुरोर्वृन्दावनन्यः करोति परया भक्त्या तदेतत्कवचं पठन् पङ्गुकुब्जश्च पौगण्डः पूर्णाङ्गो जायते ध्रुवम् शेषाश्च कुष्ठपूर्वाश्च वश्यन्त्यामयराशयः अष्टाक्षरेण मन्त्रेण स्तोत्रेण कवचेन च बृन्दावने सन्निहितमभिषिच्य यथाविधि यन्त्रे मन्त्राक्षराण्यष्टौ विलिख्यात्र प्रतिष्ठितम् षोडशैरुपसारैश्च सम्पूज्य त्रिजगद्गुरुम् अष्टोत्तरशतक्याभिरर्चये कुसुमाधिभिः फलैश्च विविधैरेपगुरोरर्पां प्रकुर्वतः नामश्रवणमात्रेण गुरुवर्यप्रसादतः भूतप्रेतपिशाचाद्या विद्रवन्ति दिशो दश पठे चेतत्रिकं नित्यं गुरोर्वृन्दावनान्तिके दीपं संयोज्य विद्यावान् सुखेन विजयी भवति राजचोरमहाव्याघ्रसर्पनक्रादिपीडनात् कवचस्य प्रभावेण भयं तन्यसजायते सोमसूर्योपरागादिकाले वृन्दावनान्तिके कवचादिकमिदं पुण्यमप्पणाचार्यदर्शितम्
जपेद्यः सधनं पुत्रान् भार्यां च सुमनोहराम् ज्ञानं भक्तिं च वैराग्यं भुक्तिं मुक्तिं च शाश्वतीम् सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः इति श्रीमदप्पणाचार्यविरचितम् श्रीराघवेन्द्रकवचम् सम्पूर्णम्।